ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताशरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्। अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्भ्रामकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान्। दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति च जठरं समीयुः तदेदमेकार्णवमास विश्वम्। तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिलजीवदाम्ना। चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम्। ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्। तदेतदम्भोरुहकुड्मलन्ते कलेबरातोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत्। सम्पुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वास विष्णो। इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। Very nice recitation, Bhagini. Excellent. Only the 9th shloka was not clear to me. Could you repeat that? विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम्।
Not able to hear. Only in the second pada, Pralinan, I can hear it as Pralinan. You're saying Okay. Okay. Apart from that, slightly actually. Vilokya lokan akhilan pralinan. Correct. That's it, Bhagini. Namaste, Bhagini. Namaste, Bhagini. You can start. Okay. Om Namo Bhagavate Vasudevaya. Om Shri Krishnaya Parabrahmane Namaha. Atha Srimannarayaniyam Ashtamam Dashakam Pralayavarnanam Jagat Srishti Prakara Varnanancha एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चातिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषेः जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्रबोधय त्वां किल विश्वनाथ विभूत्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेददम्भोरुहकुङ्मलन्ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधाम विध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितराव विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्त भूमा मम रोगराशिं निरुन्धिवातालय वास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकाशवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते
Very nice, Bhagini. Excellent. But in the title, can you repeat? Because I think you're missing the Ditvam there. Repeat the title. Title. Okay. Chapter name. Okay. Om Shri Gurubhyo Namaha. Om Namo Bhagavate Vasudevaya. Om Shri Krishnaya Parabrahmane Namaha. Atha Shrimannarayaniyam Ashtamam Dashakam Pralayavarnanam Jagat Ashtamam. Srishti Ashtamam doesn't have Mahaprana. Ashtamam. Ashtamam. Okay, ma'am. Not Ashtamam. Ashtamam. Okay. Ashtamam Dashakam Pralayavarnanam Jagat Srishti Prakara Varnanancha. Here you had missed the Ditvam. Jagat Srishti Prakara. That you got corrected now. 8th shloka, 4th line, Bhagini. Could you repeat that? Yes, ma'am. 4th pada. Kalakhya Shakti Pratama Prabudha Prabodhayatvam Prabodha. Okay. Prabodhayatvam Kila Vishwanath. Okay, ma'am. Okay. 11th shloka, first pada, Bhagini. Yes, ma'am. Tade tadambhoruhakummalante kalebara Kudmalante. Kudma. I'm not able to hear the Kudma. Kungma, right? Kudma. Da plus ma. Kudmalante. Okay. Tade tadamboruha kudmalante. Okay. Okay. Similarly, the ending, you can end the, Dashakam. Iti Srimannarayani. Can you repeat that? Okay. Iti Srimannarayaniye Pralayavarnanam Jagat Srishti Prakara Varnanam Cheti Ashtamam Dashakam Samaptam. Now it is correct. You had earlier recited as Prakasha in the ending. Okay. Now it is correct again. Dhanyavadaha. Thank you. Namaste, Bhagini. Namaste, Bhagini. Om Shri Gurubhyo Namaha. Harihi Om. Om Namo Bhagavate Vasudevaya. Om Shri Krishnaya Parabrahmane Namaha. Atha Shrimannarayaniyam Ashtamam Dashakam Pralayavarnanam Jagat Srishti Prakara Varnanancha. एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्म ब्रह्मा भूय त्वत् एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युग सहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषान्तो सुप्त प्रबोधन समास्ति तदापि सृष्टिः पञ्चाशदप्त मधुना स्ववयोर्थरूपम् एकं परार्थमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनिताद्गथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुः तदेतमेकार्णवमास विश्वं तदैव वेशे फणिराजिशेषे जलैगशेषे भुवनस्मशेषे आनन्दसन्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्राबोधयत्ये दिशता किलातौ
त्वया प्रसुप्तं परिशुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति प्रथमप्रबुद्धा प्राबोधयत्वाङ्खिल विश्वनाथ विबुध्य च त्वं च जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनात् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिं ततस्त्वतीया यतिनाभिरन्ध्रात् उदञ्चितं किञ्चिन दिव्यपद्मं निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानं तदेततं भोरुह कुट्मलन्ते पथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधाम बिभ्वान्तमलं न्यकृन्तत् सम्फुल्लपत्रे निरता विचित्रे तस्मिन् भव वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्था पितपद्मयोनिः अनन्त भूमा मम रोगराशिं निरुन्धिवातालय वास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Namaste, Bhagini. So, first thing is you slightly reduce the speed, Bhagini. Okay. The speed you're getting too many mistakes actually. Like first shloka, can you recite the third pada? ब्रह्मा एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्म ब्रह्मा भूयस्त्वत्व एवाप्यवेत्ता Stvatta. भूयस्त्वत्त न ಹೌದು ಭೂಯಸ್ತ್ವತ್ತ भूयस्त्वत्त एवाप्यवेदान् correct. Sixth shloka, first and second pada, Bhagini. तथैव वेशे Tavaiva veshe. तवैव वेशे फणिराजिशेषे जले Sheshe, not seshe. Sheshe. तवैव वेशे फणिराजिशेषे जलैगशेषे भुवन स्मशेषे Bhuvanesma sheshe. तदैव वेशे फणिराजिशेषे जलैगशेषे भुवने स्मशेषे Okay. Seventh shloka, Bhagini. Full? Seventh shloka. कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किला तौ त्वया प्रसुप्तं परिशुद्धशक्ति व्रजेन तत्राखिल जीवधाम्ना Can you repeat the second pada alone, Bhagini? प्रबोधयेत्यादिशता किलादौ Prabodha. Here it is not dirgha. Prabodha. प्रबोधयेत्यादिशता किलादौ Okay. In certain places, Saraswati sir and Shankara sir, these two are getting interchanged. As in seventh shloka, Tvaya prasuptam parisupta shakti. I could hear it as parishupta shakti.
Okay. In certain places, not all the sir and sure are getting confused. Okay. Because that I think that is because of the speed. You'll slightly reduce the speed and you Okay. will get Okay. everything correct. Okay. Okay. 10th shloka, second pada bhagini. ऊतञ्चितं किञ्चन दिव्यपद्मम्. Now it is correct. Kinchina, you got it. Now it is correct. So, 12th shloka, first pada. संफुल्लपत्रे नितरा विचित्रे. Now it is correct. Niratha, you got it. Now it is correct. Narayana, that line, can you recite the ending? Narayana. नारायणाखिल गुरो. Khila, Ki Mahaprana. नारायणाखिल गुरो भगवन् नमस्ते. What is it? Narayanakhila Guro Bhagavan Namaste. नारायणाखिल गुरो भगवन् नमस्ते. नारायणाखिल गुरो भगवन् नमस्ते. Correct, Bhagini. Okay. Correct. Thank you. Namaste, Bhagini. Namaste. Namaste, Bhagini. Shall I start? Yes, Bhagini. Om Shri Gurubhyo Namaha. Hari Om. Om Namo Bhagavate Vasudevaya. Om Shri Krishnaya Parabrahmane Namaha. Atha Srimannarayaniyam Ashtamam Dashakam Pralayavarnanam Jagat Srishti Prakaravarnanancha एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्ध जन्मा ब्रह्मा भूयस्वत्त एवाप्यदे वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् तोयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्यस्तुल्यां सृष्टिं करोत्यनुदिनं स भवत् प्रसादात् प्राग्ब्राह्मकल्पजनुषाञ्च परायुषान्तो सुप्त प्रबोधनसमाप्ति तदपि सृष्टिः पञ्चाशदप्तमधुना स्वयोधरूपम् एकं परार्थमतिवृत्य वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत्विलासान् दिनावसानेथ सरोजयोनिः सुषुप्तिकामास्त्वयि सन्निलिल्ये जगन्ति छत्वज्झठरं समीयुः तदेदमेका नवमास विश्वम् तवैव वेशे पनिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्त्रानुभव स्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्याधिशत किलादौ त्वया प्रसोप्तं परिसोप्तशक्तिव्रजेन तत्र किल जीवधाम्नाम्
चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति प्रथम प्रबुद्ध प्राबोधयद्वा किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विबुध्य सत्त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात् मतया निजान्त तिथेषु शिष्पेषु तदाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्द्रात् उदञ्चति किञ्चन दिव्यपद्मम् निलीन निःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतम्बोरुहकुड्मलन्ते कलेवरात्तोयपते प्ररूढम् बहे निरीतं परितस्फुरद्भिः स्वधामभिद्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितराव विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासी स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन् ननु पाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते There are most of the places where Mahaprana is not required and you add it. Okay. Few of them I'll tell you, like in Ashtamam, it's not Mahaprana. Ashtamam, it's not Ashtamam. Ashtamam. Okay. Then in the 9th shloka, 4th line Bhagini, it is Thiteshu. First is Mahaprana, second Te is not Mahaprana. It got interchanged. You said Sthiteshu. 9th shloka, 4th pada. Sthiteshu. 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 First is Mahaprana, second is not Mahaprana. I underlined, but changed. It got changed. First was Alpa and second was Mahaprana. Okay. And in the second shloka, 3rd pada Bhagini. Nidratyasau tvayi niliya samam swasrishtaihi. Srishtaihi, correct. Srishtaihi, it was heard as Mahaprana, now it is correct. Okay. 4th shloka, 4th pada. Paschadinavataran. Correct. 5th shloka, 2nd pada. 5th one. 5th one. Sushupti kamasvayi sannililye. Correct. Ma also was heard as Dirgha, now it is correct. Oh, right. 6th shloka, 3rd pada. Ananda Sandranubhavaswarupaha. Bhavaswarupaha. Ditvam was missing. Mahaprana. Bhavaswarupaha. Okay. Bhavaswarupa. 9th shloka, you repeated. 11th shloka, 2nd pada. Second.
ते तदेव दम्भोरुह कुड्मलन्ते तदेतदम्भोरु तदेत तदेव दम्भोरुह third first no the first one is the first the they is third one the again is the first one the dambhoru dam is third one okay 1 3 1 3 tadetadambhoruha तदेद दम्भोरुह continue तदेदतम्भोरुह कुड्मलन्ते कलेभरातो इत्तो कलेभरातो यपते प्ररूढं महाप्राणम् prarudham dha is mahapranam प्ररूढं kale barat it is I could hear it kale barat it is kale barat okay then the same thing ashtamam I already corrected you leave with the corrections by giving okay Namaste Bhagini. namaste bagini Shall I start? please Om Shri Gurubhyo Namah Hari Om Om Namo Bhagavate Vasudevaya Om Shri Krishnaya Parabrahmane Namah Atha Shriman Narayaniyam Ashtamam Dashakam Pralayavarnanam Jagat Srishti Prakara Varnanancha Evan Tavat Prakrita Prakshayante Brahme Kalpe Hyadime Labdha Janma Brahma Bhuyastvatta Evapya Vedan Srishting Chakre Purvakalpopamanam Soyang Chaturyuga Sahasramitanyahani Tavan Mitasharajanir Bahusho Ninaya Nidryatya Sautvayi Niliya Samam Swasrishtaihi Naimittika Pralayamahuratasya Ratrim Asmadrisham Punarahar Mukhakritya Tulyam Srishting Karotyanudinam Sabhavat Prasadat Pragbrahmakalpa Janushang Cha Parayushantu Supta Prabodhana Samastita Datpi Srishtihi Panchashadabdamadhuna Swavayortharupam Ekam Paradhamativritya hi vartate sau Tatrantyratri janitan kathayami bhuman Paschadinavatarane cha bhavat vilasan Dinavasanetha sarojayonihi Sushuptikamastvai sannililye Jaganti chatvajjataram samiyuhu Tadedame karnavamasa vishwam Tavaiva veshe phanirajisheshe Jalaikasheshe bhuvane smasheshe Ananda Sandranubhavaswarupah Swayoga Nidra Parimudritatma Kalakhya Shaktim Pralayavasane Prabodhayetyadishata kiladau Tvaya prasuptam parisupta shaktivrajena tatra khila jivadhamna Chaturyuganang cha sahasramevam Tvayi prasupte punaradvitiye Kalakhya shaktif prathama prabuddha Prabodhayatvang khila vishwanatha Vibudhya
त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेददम्भोरुहकुर्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Very nice, Bhagini. Here and there, Mahapranas can be heard a little more. Otherwise, it is going good. Oh. A little more, you can stress on the Mahapranas. You can clearly show Okay. them. And can you repeat only the 9th shloka, first pada? विबुध्यच्छत्वं जलगर्भशायिन् Here you are missing the Anuswara rule, Bhagini. Vibudhya chatvan jalagarbha. Chatvan jalagarbha. Chatvam you are saying. विबुध्यच्छत्वं जलगर्भशायिन् Correct. Okay. Only this, Bhagini. Dhanyavada. धन्यवादः